इषभ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यो प्रतिदधानेभ्यश्च आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्युभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सखाभ्यश्च धावद्भ्यश्च वो नमो नमो अश्वेभ्यो वो नमः नमः व्याधिरेभ्यो विविध्यतेभ्यश्च वो नमो नमः उगराभ्यश्च वो हतेभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमः भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यक्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः सक्षभ्योऽर्थकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो वो नमो नमः मृगयुभ्यश्वरिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिमिष्ठाय च नमः प्रपद्यते च व्युक्तकेशाय च नमः सहस्राक्षाय च नमो गिरिशाय च शिप्रविष्टाय च नमो मेघुष्टमाय च शुभते च नमो ह्रस्ताय च वामनाय च नमो बृहते च ऋषीयसे च नमो वृद्धाय च प्रथमाय च नमः आशवे चाजराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः श्रोतस्याय च दीव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च साम्याय च नमो मन्याय च कक्ष्याय च नमः